सर्वेभ्यः राम राम राम। सर्वेभ्यः अष्टाध्यायी सूत्रार्थ प्रवेशे स्वागतम्। मंगलश्लोकाः। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। गत कक्षायाम् अस्माभिः व्याकरणस्य स्वरूपं किम् इत्यादिकं सर्वं तत्र चर्चितम् अस्माभिः। इदानीम् अक्षरसमाम्नायः शब्दशास्त्रमिदं शब्दाः कथं भवन्ति इति चेत् वर्णात्मकाः भवन्ति। वर्णस्य आदौ ज्ञानं भवेत्, तदनन्तरं शब्दस्य ज्ञानं भवति, शब्दज्ञानपूर्वकं वाक्यस्य ज्ञानम् इति कृत्वा क्रमः प्रवर्तते। तत्र अक्षराणां ज्ञानं भवेत्, वर्णानां ज्ञानं भवेत् इत्यर्थं सूत्रकारः अक्षरसमाम्नायः अथवा माहेश्वराणि सूत्राणि इति माहेश्वरसूत्राणां प्रणयनं करोति। आचार्यः स्वयं न करोति, साक्षात् महेश्वरात् उक्तानि एतानि सूत्राणि पश्यामः। आदौ वयं सर्वे वर्णान् कथं जानीमः इति चेत् स्वराः इति एको भागः, व्यञ्जनानि इति अपरो भागः इति वर्णानां ज्ञानम् अस्माकम् अस्ति। अ आ इ ई उ ऊ ऋ ऋ लृ ए ऐ ओ औ अम् अः इति एवं स्वराणां ज्ञानम् अस्माकम् अस्ति। स्वराः इति उच्यन्ते। अनन्तरं व्यञ्जनानि इति सन्ति, यत्र कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः इत्युक्ते एते वर्णाः वर्गरूपेण तिष्ठन्ति। वर्गं नाम संघः, ग्रूप् इति वक्तुं शक्यते। तत्र आदिमो वर्णः क इति अस्ति, अतः अस्य कवर्गः इति नाम। येषु अथवा अस्मिन् वर्गे वर्णाः के सन्ति इति चेत् क, ख, ग, घ, ङ। अग्रे चवर्गे च, छ, ज, झ, ञ। अनन्तरं टवर्गः, यत्र आदिमो वर्णः टकारः, ट, ठ, ड, ढ, ण। अनन्तरं तवर्गः, त, थ, द, ध, न। एवं पवर्गस्य आदिमो वर्णः पकारः, सवर्गः प, फ, ब, भ, म इति वर्गीयव्यञ्जनानि एतानि। अनन्तरम् अवर्गीयव्यञ्जनानि य, र, ल, व, श, ष, स, ह इति कृत्वा। एवं च वर्णानां ज्ञानं सर्वेषाम् अस्ति। अयं मातृकापाठः। मातृकापाठरूपेण सर्वासु भाषासु एते एव वर्णाः, सर्वासु भाषासु नाम भारतीयभाषासु अयं वर्णक्रमः वर्तते। वर्णमाला इति उच्यते। अत्र स्वराः व्यञ्जनानि च इति कृत्वा तत्र प्रविभागः भवति। एते एव वर्णाः सर्वत्र पठिताः भवन्ति। अनेन क्रमेण वयं सर्वे जानीमः। परं सूत्रकारः किं करोति इति चेत् अनेन क्रमेण शास्त्रे क्लेशः भवति इति कृत्वा माहेश्वराणि सूत्राणि उपयुज्य वर्णान् उपदिशति। तत्र स्वशास्त्रे अस्य उपयोगः भवतु इति कृत्वा पश्यामः। माहेश्वरसूत्रेषु वर्णानां पाठः कथमस्ति इति चेत् एवमस्ति। अ, इ, उण्, ऋ, लृक्, ए, ओङ्, ऐ, औ, च,
ह य व र ट ल न न्य म ङ न न म झ भै घ ढ धश ज ब ग ड दश ख फ छ ठ थ च ट त व क प य श श स र ह ल इति एवं माहेश्वर सूत्राणि उक्तानि सन्ति यत्र अकारादारभ्य अ इ उ इति आरभ्य ऐ औ च पर्यन्तं सर्वे स्वराः पठिताः सन्ति। अत्र कश्चन सन्देहः स्यात् सर्वे स्वराः इति उच्यते परन्तु अत्र आकारः न पठितः खलु ईकारः न पठितः खलु ऊकारः दीर्घः न पठितः खलु तर्हि सर्वे स्वराः कथम् इति चेत् अग्रे तत् स्पष्टीभवति। आदौ अकारादारभ्य चकारपर्यन्तम् ऐ औच् इति औकारपर्यन्तं सर्वे स्वराः पठिताः। अनन्तरं पञ्चमसूत्रं तावत् हयवरट् इति अत्र अवर्गीयव्यञ्जनस्य चत्वारि व्यञ्जनानि पठितानि। लण् इति सूत्रे अपि अवर्गीयव्यञ्जनस्य एकं व्यञ्जनं पठितं। तदनन्तरं यमगणनम् इत्यारभ्य क प इति पर्यन्तं सर्वाणि वर्गीयव्यञ्जनानि पठितानि। अनन्तरं पुनः अन्ते अवर्गीयव्यञ्जनानां त्रीणि व्यञ्जनानि श श सर् अनन्तरं पुनः ह इति अकारः। अयं हकारः द्विवारं पठितः। हयवरट् इत्यत्र एकवारं हल् इति सूत्रे द्वितीयम् इति कृत्वा द्विवारं हकारः पठ्यते। तस्य प्रयोजनम् अग्रे अस्ति तद् अग्रे स्फुटीभवति इति एवं कृत्वा माहेश्वराणि सूत्राणि अनेन अथवा माहेश्वरसूत्रस्य किं प्रयोजनम् इति चेत् अग्रे स्फुटीभवति। अयं अथवा एतानि सूत्राणि कदा पठितानि माहेश्वरेण अथवा महेश्वरेण शिवेन कदा एतानि सूत्राणि पठितानि इति चेत् अयं श्लोकः प्रसिद्धः वर्तते। नृत्तावसाने नटराजराजो ननाद ढक्कां नव पञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम् इति। नटराजराजः इत्युक्ते ईश्वरः नृत्यस्य अवसाने नाट्यस्य अन्ते ढक्कां डमरुगं नवपञ्चवारं ननाद नवपञ्चम् इत्युक्ते चतुर्दशवारम् इति नव च पञ्च च इति नवपञ्च नवपञ्चवारं किमकरोत् ननाद ननाद इत्युक्ते नादं कृतवान्। किमर्थम् इति चेत् सनकादिसिद्धान् उद्धर्तुकामः एवं कृतवान्। सनकादि मुनयः सन्ति अथवा सिद्धाः सन्ति तान् उद्धर्तुकामः तेषाम् उद्धरणार्थं ज्ञानबोधनार्थं वा अथवा मोक्षसाधनार्थं वा नवपञ्चवारं ढक्कानादं कृतवान्। तदेव शिवसूत्रजालम् एतत् विमर्शे शिवसूत्रजालं तदेव यत् योऽयं नादः तस्मात् अपगतः आगतः तस्यैव अ इ उण् ऋल् ऋक् ए ओङ् ऐ औच् हयवरट् इति एवं कृत्वा तत्र नादः जातः। तस्य शिवसूत्रजालम् इति नाम अपि वर्तते। तत् व्याकरणशास्त्रस्यापि उपयोगं भवति। मुख्यतः ऐ उण् इति सूत्रं तावत् महेश्वरेण ढक्कानादेन यत् कृतं तत् किमर्थम् इति चेत् मोक्षसाधनार्थं सनकादिसिद्धानां कृते मोक्षसाधनार्थं कृतं। परन्तु पाणिनिः तस्य उपयोगम् अस्मिन् शास्त्रे व्याकरणशास्त्रे अपि करोति। एतद्विमर्शे शिवसूत्रजालम् अस्य शिवसूत्रजालम् इत्यपि शिवसूत्रम् शिवसूत्रजालम् इत्यपि जालम् इत्युक्ते नेट् इति एतद्विमर्शे शिवसूत्रजालम् इति तस्य नामकरणं जातं वर्तते। अस्तु इदानीम् अ इ उण् ऋल् ऋक् ए ओङ् ऐ औच् इति सूत्राणि पठितानि। तत्र
प्रत्याहारः इति कश्चन शास्त्रीयः व्यवहारः वर्तते। प्रत्याहारः नाम उदाहरणार्थम् अत्र पश्यन्तु। अ इ उण् इति अस्ति, ऋल् ऋक् ए ओङ् ऐ औच् इति अस्ति। येषु अन्तिमो वर्णः व्यञ्जनः अन्तिमो वर्णः व्यञ्जनमस्ति, न क ङ च इति। अत्र अनेन व्यञ्जनेन सूत्रकारः किं करोति इति चेत् प्रत्याहारं करोति। तत्र आदिमम् अकारम् आरभ्य अथवा आदिमम् अकारं गृहीत्वा चकारं च योजयति। अ इति आरभ्य चकारपर्यन्तं ये वर्णाः पठिताः ते सर्वे इत्युक्ते अ च इत्युक्ते अच् इति रूपं तस्य आयाति। तन्मध्ये ये सन्ति ते सर्वे स्वराः भवन्ति, वर्णाः भवन्ति। इत्युक्ते अच् इति प्रत्याहारः, तन्मध्यपतिताः एतन्मध्यपतिताः अकार चकार मध्ये ये वर्णाः पतिताः ते अत्र अच् पदेन गृह्यन्ते। अकारस्य अच् इति नाम, इकारस्य अच् इति नाम, उकारस्य अच् इति नाम, एवं मध्ये पतितानां वर्णानां सर्वेषाम् अच् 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 इति नाम भवति। परन्तु अत्र ण क ङ इति अस्ति खलु व्यञ्जनानि, तेषां ग्रहणं न भवति। अच् इत्युक्ते अ इ उ ऋल् ऋ ए ओ ऐ औ इति एवं स्वराणां ग्रहणं भवति। अच् इति स्वराणाम् अपरा संज्ञा। ये जो अ इ उ ऋल् ऋ ए ओ ऐ औ ये जो वर्ण है, इसको अच् ये संज्ञा दी गई है, संज्ञा नाम नामकरण किया गया है। यानी अच इस पद से हम सारे स्वरों का ज्ञान करते हैं, अथवा दूसरे शब्दों से कहा जाए तो ये सारे जितने भी स्वर हैं उसका ये अच ये नाम है। तो अकार को भी हम अच कहेंगे, ई को भी अच कहेंगे, उ को भी अच कहेंगे। ऐसे सारे जितने भी अकार से लेकर चकार पर्यंत जितने भी वर्ण हैं उन सबका अच ये संज्ञा दी गई है। इति अयं प्रयोगः। यत्र यत्र अच् इति उच्यते तत्र सर्वत्र अस्माभिः कस्य ग्रहणं कर्तव्यं? स्वराणां ग्रहणं कर्तव्यम्। अकारादारभ्य औकारपर्यन्तं ये स्वराः सन्ति तेषां सर्वेषां ग्रहणं कर्तव्यम्। एवमेव अनेनैव प्रयोगेण अथवा अनेनैव न्यायेन हकारादारभ्य ह इति अस्ति, हकारादारभ्य अन्तिमो वर्णः ल, एतद् पर्यन्तं ह ल हल् इति सूत्रम्। हल् इति एका संज्ञा। तन्मध्ये ये वर्णाः भवन्ति तानि सर्वाणि अत्र हल् पदेन गृह्यन्ते। ह इति आरभ्य लकारपर्यन्तं मध्ये ये वर्णाः पठिताः सन्ति ते सर्वे अपि हल् पदवाच्यानि भवन्ति अथवा हल् इति पदेन गृह्यन्ते। इदानीं ज इति वर्णस्यापि हल् इति संज्ञा, कप इत्यत्र पकारस्य हल् इति संज्ञा, एवं ञमङणनम् इत्यत्र नकारस्य हल् इति संज्ञा। हल् इत्युक्ते एतानि सर्वाण्यपि व्यञ्जनानि। एवं च इत्युक्ते आदिमो वर्णः, सूत्रस्य आदिमो वर्णः सूत्रस्य अन्तिमो वर्णः एव भवेत् इति नियमः नास्ति। नियमः कः इति चेत् अन्तिमो वर्णः शशसर् इति रकारः, कप इत्यत्र यकारः, व इति वकारः एव प्रत्याहारेषु अन्तिमो वर्णः स्यात्। आदिमो वर्णः यः कोऽपि भवितुम् अर्हति। उदाहरणार्थम् एकं सूत्रम् अष्टाध्यायी मध्ये वर्तते। एकाचो बशो भष् झषन्तस्य ध्वोः इति एकं सूत्रं वर्तते। अष्टमे अध्याये इदं सूत्रं। तत्र एकाचो बशो भष् इति उच्यते। बष् इत्युक्ते बगडदश बष्, बकारादारभ्य शकारपर्यन्तं तस्य भष् इति आदेशो भवति। भष् इत्युक्ते भ इति आरभ्य जभै इति भकारादारभ्य घ ढ ध ष भष् इति एतेषां ग्रहणं कर्तव्यम्। एकाचो बशो भष् झषन्तस्य ध्वोः इत्यत्र एवं क्रमेण अस्ति।
एवमेव क्वचित् अट् इति प्रत्याहारः। अट् इति प्रत्याहारे किं किं भवति? अकारादारभ्य हयवरट् इति टकारपर्यन्तं सर्वे स्वराः अवर्गीय व्यञ्जनेषु हकार यकार वकार रेफाः इति एतेषां ग्रहणं भवति। अण् इति उच्यते तर्हि अकारादारभ्य लण् इति नकारपर्यन्तम् इत्युक्ते सर्वे स्वराः व्यञ्जनेषु हकार यकार वकार रेफः लकारश्च अण् इति प्रत्याहारे। एवं कृत्वा तत्र प्रत्याहाराः ज्ञेयाः। अवगतं वा? अस्तु। एवम् अन्यानि अपि ज्ञातव्यानि, अन्यानि ज्ञेयानि इति सन्ति। अस्तु, अग्रे इदानीं माहेश्वरसूत्रेषु अनुपदिष्टाः वर्णाः केचन सन्ति। क्षम्यताम्। माहेश्वरसूत्रेषु अनुपदिष्टाः केचन वर्णाः सन्ति। अनुपदिष्टाः वर्णाः नाम येषां पाठः सूत्रे न पठितः, येषां ग्रहणं न कृतं। ते के इति चेत् आदिमो वर्णः अनुस्वारः अम् अह इति अस्ति। वर्णमालायां स्वराः कथं सन्ति इति चेत् अ आ इ ई इति आरभ्य अन्ते अम् अह इति अस्ति। अयम् अम् इति अनुस्वारः प्रत्याहारसूत्रे अथवा माहेश्वरसूत्रे उपदिष्टः नास्ति। कुत्रापि ऐ उण् ऋल् ऋक् ए ओङ् ऐ औच् हयवरट् लण् यमगणनम् इत्यादिषु सूत्रेषु कुत्रापि अम् इति अथवा अनुस्वारस्य उल्लेखः नास्ति, अनुस्वारस्य पाठः नास्ति। उदाहरणार्थं यथा अंशः इत्यत्र अम् अनुस्वारः, किंशुकः इत्यत्र किम् इति मक अनुस्वारः। अयम् अनुस्वारः प्रत्याहारसूत्रेषु न पठितः। एवमेव विसर्गः अपि अम् अह इति वर्णमालायां मातृकापाठे यथा भवति अम् अह इति विसर्गः, स विसर्गः अपि अत्र प्रत्याहारसूत्रे अथवा माहेश्वरसूत्रे न पठितः। यथा हरः इत्यत्र विसर्गः, हरिः इत्यत्र विसर्गः, गुरुः इत्यत्र विसर्गः श्रूयते। अयं विसर्गः माहेश्वरसूत्रेषु न पठितः। जिह्वामूलीयः एवमेव विसर्ग एव क्वचित् अह् इति भवति। अन्तःकरणं दुःखम् इति तत्र अह् इति योऽयं विसर्गस्य जिह्वामूलीयकरणं भवति। तत् अथवा जिह्वामूलीयवर्णः तावत् अत्र माहेश्वरसूत्रेषु न पठितः, न दृश्यते कुत्रापि। एवमेव उपध्मानीयस्यापि उल्लेखः नास्ति। जिह्वामूलीयः अन्तःकरणं दुःखम् इति, उपध्मानीयः वृक्षः पतति, वृक्षः इति विसर्गस्य उफ् इति कृत्वा ध्वनिः, सोऽपि उपध्मानीयः अत्र माहेश्वरसूत्रेषु उपदिष्टः नास्ति। एतेषाम् अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपध्मानीयः इति एतेषां वर्णानाम् अयोगवाहाः इति लोके प्रयोगः, संज्ञा अस्ति। लोके तस्य व्यवहारः अयोगवाहाः इति शब्देन भवति। अयोगवाहाः इत्युक्ते को अर्थः अस्य शब्दस्य इति चेत् नास्ति योगः, न योगः अयोगः, तस्य योगः नास्ति। योगः नाम तस्य प्रवेशः। माहेश्वरसूत्रेषु उपदेशः नास्ति, परन्तु तथापि प्रयोगं वाहयन्ति। लोके अथवा शब्देषु तेषां प्रयोगः अस्ति। मोनुस्वारः इति सूत्रकारः वदति, मकारस्य अनुस्वारो भवति इति वदति। अनुस्वारः कुत्र अस्ति माहेश्वरसूत्रेषु इति चेत् न पठितः, परन्तु शास्त्रे तस्य प्रयोगः भवति। खरवसानयोर्विसर्जनीयः इति कृत्वा तत्र सूत्रकारः विसर्गं शास्ति। विसर्गः विसर्जनीयः कुत्र पठितः वर्णमाला अथवा माहेश्वरसूत्रेषु विसर्गः कुत्र पठ्यते इति चेत् तत्र न पठ्यते, परन्तु तस्य प्रयोगः भवति। अतः न योगः नास्ति, परं तस्य प्रयोगः भवति इति कृत्वा तस्य अथवा एतेषाम् अनुस्वार विसर्ग जिह्वामूलीय उपध्मानीयानाम् अयोगवाहाः इति नाम। एवं च
माहेश्वरसूत्रे सूत्रेषु वर्णानां पाठः कृतः। इदानीं सूत्रं सूत्रम् इति बहुवारं श्रूयते। सूत्रं नाम किम्? सूत्रं कथं भवति? किं नाम सूत्रं? कथं भवति चेत् तस्य सूत्रम् इति नाम भवति इति चेत् पश्यामः। सूत्रस्य आदौ लक्षणं, तदनन्तरं तस्य प्रभेदाः इति। आदौ तावत् सूत्रस्य लक्षणम्। अल्पाक्षरम् असंदिग्धं सारवत् विश्वतो मुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः। अल्पाक्षरम् अनन्तरम् असंदिग्धं सारवत् विश्वतो मुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इति सूत्रस्य लक्षणम्। सूत्रं किं भवति अथवा कथं भवति इति चेत् आदौ तावत् अल्पाक्षरं भवति। सूत्रम् इत्युक्ते किम् इति चेत् यत्र संक्षिप्तं भवति, विषयः संक्षेपरूपेण यदा प्रस्तूयते तत्र सूत्रम् इति अस्ति नाम। सूत्रम् इति लोके तन्तोः अपि नाम, सूत्रम् इति संक्षिप्तम् इत्यस्यापि नाम। सूत्ररूपेण उच्यते इति चेत् को अर्थः? अल्पाक्षरेण उच्यते इत्यर्थः। अल्पाक्षरं तत्र लम्बं वाक्यं न स्यात्। अल्पैः अक्षरैः विषयः यत्र प्रस्तूयते तत् सूत्रम् इति भवति। अल्पाक्षरम् इत्युक्ते संक्षिप्तं, कंडेन्स्ड् इति यथा वक्तुं शक्यते। एवमेव यदि अल्पाक्षरं भवति तर्हि विषयाः संदिग्धाः भवन्ति खलु। यदा वयं सर्वं शार्ट् रूपेण यथा लघुरूपेण यदा वार्तालापं कुर्मः तर्हि किं भवति इति चेत् सन्देहः भवति, किम् उच्यते, किम् अस्ति वा नास्ति वा, अवगतं वा नावगतं वा, किम् अपेक्षितं नापेक्षितम् इति सर्वं तत्र असन्दिग्धं भवति। परन्तु सूत्रं कथं स्यात् इति चेत् अल्पाक्षरं स्यात्, परं तत्र सन्देहः न स्यात्, सन्देहरहितं स्यात् सूत्रम्। यस्य विषयस्य कृते सूत्रं प्रणीतं वर्तते, यद्विषयं सूत्रं प्रस्तौति तत्र सन्देहः न स्यात्, विषयस्य सन्देहः न स्यात्, विषये सन्देहः न स्यात्, असन्दिग्धं स्यात्, सन्देहरहितम्, अन्यच्च अल्पाक्षरं स्यात्। एवमेव तृतीयं लक्षणं तस्य सारवत् स्यात्, बहु गभीरं स्यात्। इत्युक्ते विषयस्य प्रस्तावनं गंभीररूपेण कुर्यात्, लघुरूपेण जालजालरूपेण तथा न स्यात्। गंभीररूपेण विषयस्य प्रस्तावनं तत् सूत्रेण कृतं स्यात्, तथा सूत्रमिति उच्यते, सारवत्। एवमेव विश्वतो मुखं, तस्य एकेन सूत्रेण बहूनां लक्ष्याणां साधनं स्यात्। इत्युक्ते विस्तृतं तस्य उपयोगः स्यात् सूत्रेण। अतः विस्तृतोपयोगी यदस्ति अथवा विश्वतो मुखं, तस्य मुखं सर्वत्र प्रसृतं स्यात्। विश्वतो मुखम् इति यदा भवति, एकेन सूत्रेण बहूनां लक्ष्याणां साधनं स्यात्, तथा सति तत् सूत्रम् इति उच्यते। सारवत् विश्वतो मुखम्। अग्रे अस्तोभम्। अस्तोभं नाम व्यर्थांशरहितम्। इदम् एकं सूत्रं वर्तते, परं तस्य अस्मिन् सूत्रे अयम् अंशः व्यर्थः। उदाहरणार्थं न धातुलोप आर्धधातुके इति एकं सूत्रं। तत्र यदि न इति पदं निरर्थकं, तस्य किमपि प्रयोजनं नास्ति इति चेत् तत् सूत्रम् इति न कथ्यते। एकैकमपि अक्षरं तत्र सार्थकं स्यात्, तत्र एकोऽपि अक्षरः व्यर्थः न स्यात्, अथवा क्षम्यताम्, एकमपि अक्षरं तत्र व्यर्थं न स्यात्। एवं व्यर्थांशरहितं यदस्ति तत् सूत्रम् इति उच्यते। एवम् अनवद्यं, तत्र दोषरहितमपि स्यात्, दोषराहित्यं तत्र भवेत्। निर्दोषम् इत्युक्ते इको गुणवृद्धि इति सूत्रं। तत्र इको गुणवृद्धि इति द्विवचनान्तं पदं, गुणश्च वृद्धिश्च इति गुणवृद्धि इति उच्यते। तत्र गुणवृद्धि इति द्वन्द्वसमासः, परं यदि तत्र एकवचननिर्देशः यदि अस्ति तर्हि तत् दोषाय कल्पते। अतः दोषः न स्यात्, निर्दुष्टं स्यात्, दोषरहितं स्यात्, व्यर्थाक्षररहितं स्यात्, तस्य उपयोगः
बहुत्र स्यात्, विस्तृत उपयोगं स्यात्, अन्यच्च गभीरम् अर्थं स्यात्, तस्य अर्थगाम्भीर्यं स्यात्, अन्यच्च स्पष्टं स्यात्, तत्र कुत्रापि सन्देहः न स्यात्, एतत् सर्वं संक्षिप्तं च स्यात्। यदि एतत् सर्वम् अस्ति तर्हि तत् सूत्रम् इति उच्यते। अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यम् इति यदस्ति तम् अथवा तत् सूत्रम् इति सूत्रविदः, सूत्रविदो नाम विद्वज्जनाः, सूत्रं ये जानन्ति ते सूत्रविदः विदुः, ते वेत्ति। एवं अल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यं च सूत्रं सूत्रविदो विदुः इति सूत्रस्य लक्षणम्। इदानीम् अस्माभिः एतावत्पर्यन्तं माहेश्वरसूत्राणि पठितानि। तत्र एकैकमपि अक्षरम् अल्पाक्षरम् अस्ति, तत्र एकैकमपि वर्णं तत्र सूत्ररूपेण पठितम् अस्ति, अथवा वर्णस्य पाठः तावत् सूत्ररूपेण कृतं वर्तते। अ इत्युक्ते तत्र एकेन अकारेण अकारस्य सर्वे प्रभेदाः तत्र गृह्यन्ते। सारवत् अस्ति, अल्पाक्षरम् अस्ति, असन्दिग्धं सन्देहरहितम् अस्ति। अकारेण अकारस्य ये भेदाः सन्ति, अ आ आ दीर्घः प्लुतः उदात्तः अनुदात्तः स्वरितः, एवं तेषां सर्वेषां सानुनासिकः निरुनासिकः अकारः इति सर्वे ते प्रभेदाः तत्र गृहीताः भवन्ति। अल्पाक्षरमस्ति, असन्दिग्धं भवति, सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यम् इति सर्वं तत्र एकैकस्मिन्नपि अक्षरे तत्र पठितं वर्तते। एवं च सूत्रस्य लक्षणम् इदम् इति उच्यते। इदानीं सूत्रं किम् एकरूपं भवति वा अथवा तस्य भेदाः सन्ति वा इति चेत् सूत्रस्य प्रभेदाः सन्ति। के ते भेदाः इति चेत् संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रमुच्यते। संज्ञा परिभाषा विधिः नियमः अतिदेशः अधिकारः इति षड्विधं सूत्रम्। सूत्रं कथम् अथवा सूत्रस्य प्रभेदाः के इति चेत् संज्ञा इति आदिमः प्रभेदः, यत्र संज्ञा नाम नामकरणम् अथवा डेफिनेशन्। तस्य उदाहरणार्थं वृद्धिरादैच् आ ऐ औ इति एतेषाम् अस्मिन् शास्त्रे वृद्धिः इति नाम। यत्र यत्र आ इति वर्णस्य श्रवणं कर्तव्यं तत्र तत्र किं भवति, वृद्धिः इति उच्यते। उदाहरणार्थम् एकस्य पुरुषस्य रमेशः इति नामकरणं कृतम्। सर्वत्र अयम् ईदृशः लम्बः अथवा स्थूलः कृशः एवं कृष्णवर्णः पुरुषमानीयताम् इति वक्तव्यं नास्ति। रमेशम् आह्वयतु इति चेत् सः पुरुषः आनीयते। एवम् अस्मिन् शास्त्रेपि वर्णानाम् अथवा क्वचित् शब्दानां संज्ञा इति संज्ञा कृता वर्तते, संज्ञासूत्रम्। तेन यत्र यत्र संज्ञाशब्दः प्रयुज्यते तत्र तत्र संज्ञिनः प्रत्यायनं भवति। यस्य इयं संज्ञा अस्ति स तत्र गृह्यते। इत्युक्ते संज्ञासूत्रम् इति अस्ति, यस्मिन् सूत्रे संज्ञाकरणं भवति, नामकरणं भवति इति। अन्यः प्रभेदः परिभाषा इति। परिभाषासूत्रं, परिभाषासूत्रं कथं भवति इति चेत् क्वचित् सूत्रे किञ्चित् न्यूनता भवति अथवा तस्य अर्थः अन्यथा गृहीतव्यं भवति। यत् उदाहरणार्थम् एकं वदामि। षष्ठी इति सूत्रम् अथवा क्षम्यतां षष्ठीविभक्तिः वर्तते। षष्ठीविभक्तिः लोके कथम् अथवा कम् अर्थं प्रत्यायति इति चेत् सम्बन्धम् अर्थं प्रत्यायति, सम्बन्धरूपम् अर्थं प्रत्यायति। उदाहरणार्थं रामस्य पुस्तकम् इति चेत् रामसम्बन्धी पुस्तकम् इति अर्थः भवति। परन्तु अत्र शास्त्रे षष्ठी इत्यस्य स्थानम् अकारस्य विसर्गः अथवा सकारस्य विसर्गः, क्षम्यतां सकारस्य विसर्गः इति चेत् सकारसम्बन्धी विसर्गः इति अर्थः न। अत्र तु सकारस्य स्थाने
यत्र यत्र अस्मिन् शास्त्रे षष्ठी विभक्तिर्भवति तत्र तत्र स्थाने इत्यर्थः गृहीतव्यः इत्युक्ते इंटरप्रिटेशन अस्य अन्यथा अस्मिन् शास्त्रे अस्य भिन्नः अर्थः अत्र अस्य ग्रहणं कर्तव्यं लोके प्रसिद्धस्य अर्थस्य ग्रहणं न इत्येवम् अर्थं तत्र परिभाषा इति सूत्रं कृतं क्वचित् तादृशानि सूत्राणि अस्मिन् शास्त्रे विद्यन्ते अग्रे विधिः विधिः इत्युक्ते विधानं विधानं विधिः उदाहरणार्थं अस्मात् धातोः परः अयं प्रत्ययः भवति शप् इति प्रत्ययः भवति अण् इति प्रत्ययः भवति इत्युक्ते तत्र विधानं विधीयते अथवा प्रसिद्धम् उदाहरणं इको यणचि इति अपि इत्यपि इकारस्य स्थाने यकारः विधीयते इति एवं विधानं क्रियते इति विधिसूत्राणि अपि क्वचित् सन्ति अनन्तरं नियमसूत्रं नियमसूत्रम् इति चेत् अत्रैव इदं भवेत् अत्र इदं न इति नियमनं क्रियते रिस्ट्रिक्शन इदम् अत्र भवतु इदम् अत्र न भवतु इदमेव अत्र स्यात् इदम् अत्र न स्यात् इति विधेः नियमनं भवति नियमसूत्रम् अन्यच्च अतिदेशसूत्रम् अतिदेशसूत्रं तस्य यस्य योऽयं स्वरूपः वर्तते तस्मात् भिन्नस्य तत्र स्वरूपस्य ग्रहणं कर्तव्यम् इति उदाहरणार्थम् एकम् उदाहरणं वदामि स्थानिवत् स्थानिवत् आदेशः अनल्विधौ अथवा इतोपि सरलं सूत्रं पश्यामः आद्यन्तवत् एकस्मिन् इति एकं सूत्रम् आद्यन्तवत् एकस्मिन् इति सूत्रमस्ति तत्र यदि एक एव वर्णः भवति तत्र तस्मिन्नेव आदि इति व्यवहारः अथवा तस्मिन्नेव अन्तः इति व्यवहारः अयम् अन्तिमो वर्णः इत्यपि भवितुम् अर्हति आदिमो वर्णः इत्यपि भवितुम् अर्हति इति इम्पोजिशन यद् यस्मिन् नास्ति तस्य धर्मस्य आरोपः तस्मिन् भवति इत्युक्ते यस्मिन् यो धर्मः न भवति तद्धर्मस्य आरोपः यत्र क्रियते तत्र अतिदेशः इति उच्यते तादृशानि सूत्राणि अपि अस्मिन् शास्त्रे सन्ति अतिदेश सूत्राणि इति उच्यते जिसका जो धर्म नहीं है उस धर्म का उस पर आरोप करना उसको अतिदेश कहते हैं जैसे कोई एक वर्ण है एक को हम न आदि कह सकते हैं न अंत कह सकते हैं अंतिम कह सकते हैं परंतु एक अतिदेश सूत्र ऐसा है आद्यंतवत एकस्मिन् जिसमें एक ही वर्ण को हम आदि भी कह सकते हैं या अंत भी ये आरोप कर सकते हैं आदित्व का आरोप या अंतत्व का आरोप ऐसे धर्म का आरोपण करना इंपोज करना उस पर तो इसको हम अतिदेश सूत्र कहते हैं एवं अतिदेश सूत्रः अनन्तरं षष्ठः प्रकारः तावत् अधिकारसूत्रम् इति अधिकारसूत्रं कथं भवति इति चेत् तत्र प्रकरणं भवति अनुवृत्तिः इति गतकक्षायाम् अनुवृत्तिशब्दस्य प्रयोगः कृतः अनुवृत्तिः इत्युक्ते इदं सूत्रम् अग्रिमसूत्रेषु अनुवर्तते इत्युक्ते तत्र तस्यैव विषयः प्रस्तूयते इति तस्य अधिकारः इति उच्यते उदाहरणार्थम् एकं सूत्रं प्रत्ययः इति सूत्रं वर्तते कुत्र तृतीयाध्यायस्य प्रथमपादे इदं सूत्रम् तृतीयाध्यायस्य प्रथमपादे इदं सूत्रं प्रत्ययः इति प्रत्ययः इत्युक्ते तस्य अधिकारसूत्रं तत् कियत्पर्यन्तं गच्छति पञ्चमाध्यायस्य समाप्तिपर्यन्तं गच्छति इत्युक्ते तन्मध्ये तृतीयाध्याये चतुर्थाध्याये पञ्चमाध्याये च ये सूत्राः अथवा यानि सूत्राणि पठितानि सन्ति ते सर्वे अपि प्रत्ययविषयकाः प्रत्ययो भवति इति अस्मिन् अधिकारे प्रत्ययाधिकारे पठितानि सूत्राणि प्रत्ययविषयकानि भवन्ति इति अर्थः अधिकारो नाम अनुवृत्तेः किञ्चित् विस्तृतम् अनुवृत्तेः विस्तारः एव अधिकारशब्देन उच्यते यदि तस्य विषयस्य अल्पता भवति तर्हि तस्य अनुवृत्तिः इति व्यवहारः यदि स विषयः दीर्घीभूतः भवति तर्हि तत्र अधिकारः
अनुवृत्ति उसको कहते हैं जहां पर उसका व्यवहार 1-2 सूत्र में ही या 5-10 सूत्र में समाप्त हो जाए, उसको हम अनुवृत्ति कहते हैं। अगर ये अनुवृत्ति थोड़ा सा लंबा चले, कुछ पादों के संख्या या तो कुछ अध्यायों के संख्या में चले, तो उसको हम अधिकार कहते हैं। सो अनुवृत्ति उसका छोटा स्वरूप है, अधिकार उसका बड़ा हुआ स्वरूप है। तो एवं च संज्ञा परिभाषा विधिः नियमः अतिदेशः अधिकारः इति एवं कृत्वा तत्र सूत्राणां प्रभेदः वर्तते, प्रभेदाः वर्तन्ते। इदानीं सूत्रार्थप्रवेशः इति अस्याः कक्षायाः नाम अष्टाध्यायी सूत्रार्थप्रवेशः इति। सूत्रार्थप्रवेशस्य विषये अथवा सूत्रार्थप्रवेशस्य आदौ किं कर्तव्यं, सूत्रार्थकरणं कथं, सूत्रस्य अर्थकरणं कथं कर्तव्यम् इति पश्यामः। आदौ सूत्रं, सूत्रस्य श्रवणस्य अनन्तरं किं कर्तव्यं, तत्र विद्यमानानां पदानां विभागः करणीयः, तस्य पदविज्ञानम् इत्युक्ते पदस्य ज्ञानं, पदविभागः आदौ कर्तव्यः। अनन्तरं किं भवति, इदं पदम् अथवा अस्य पदस्य का विभक्तिः इति विभक्तेः निर्णयः आदौ कर्तव्यः भवति। तदनन्तरं यदि इदं समस्तं पदं वा अथवा व्यस्तं पदं वा एकमेव पदं वा अथवा समासः अस्ति वा इति तत्र समासस्य निर्णयः कर्तव्यः इति कृत्वा अत्र आदौ तावत् पदस्य ज्ञानं भवति। पदज्ञानस्य अनन्तरं किं साधनीयम् अस्माभिः इति चेत् अत्र एतावन्तः अथवा एतावत् पदानाम् उपस्थितिः अस्ति वा अथवा अन्यान्यपि पदानि अन्यत्र अन्यस्मात् सूत्रात् आगच्छन्ति वा इति पूर्वसूत्रे विद्यमानानां पदानाम् उत्तरसूत्रेषु ग्रहणम् अस्ति वा नास्ति वा इत्यपि तत्र विमर्शः करणीयः आदौ। अनुवृत्तिज्ञानस्य अनन्तरं किं कर्तव्यम्, अन्वयः कर्तव्यः। अत्र सूत्रे विद्यमानानां पदानां पूर्वस्मात् सूत्रात् अनुवृत्तिपदानाम् अथवा एतेषां पदानाम् अनुवृत्तिपदैः सह आदौ तावत् क्रमेण अन्वयः कर्तव्यः। अन्वयस्य अनन्तरं वाक्यार्थः भवति, इत्युक्ते वाक्यार्थो नाम सूत्रार्थः। सूत्रार्थस्य अनन्तरम् उदाहरणानि इति एवं क्रमेण अत्र पाठे सूत्रार्थः भवति। आदौ तावत् सूत्रस्य श्रवणं, सूत्रस्य श्रवणानन्तरं तस्य पदविभागः, पदविभागस्य अनन्तरम् अनुवृत्तिचर्चा, अनुवृत्तेरनन्तरम् अन्वयः, अन्वयस्य अनन्तरं वाक्यार्थः इत्युक्ते सूत्रार्थः, तदनन्तरम् उदाहरणानि इति एवं क्रमेण सूत्राणां ज्ञानं भवति। इदानीं तस्य इत्संज्ञाप्रकरणम् इति अस्ति। अष्टाध्यायी अस्ति चेत् कृपया प्रथमाध्यायस्य तृतीयपादस्य द्वितीयं सूत्रं पश्यन्तु। अष्टाध्यायी अस्ति चेत् पुस्तकम् उद्घाटयन्तु। तत्र प्रथमाध्याये तृतीये पादे द्वितीयं सूत्रं, तत्सूत्रमस्ति उपदेशे जनुनासिक इत् इति। उपदेशे जनुनासिक इत्, अत्र इदं सूत्रं संज्ञासूत्रम्। अस्माभिः अत्र सूत्रस्य प्रभेदः अत्र प्रदर्श्यते। इदं सूत्रं तावत् संज्ञासूत्रम् अस्ति। संज्ञासूत्रम् इत्युक्ते नामकरणं क्रियते। अत्र आदौ तावत् सूत्रस्य श्रवणं जातम्, उपदेशे जनुनासिक इत्। इदानीं पदविभागः कर्तव्यः। उपदेशे अच् अनुनासिकः इत् इति एवं क्रमेण आदौ तावत् पदानां विभागः कर्तव्यः। उपदेशे अच् अनुनासिकः इत्। पदविभागे कृते द्वितीयं सोपानं किं, विभक्तिनिर्णयः। उपदेशे इत्यत्र का विभक्तिः, सप्तमी विभक्तिः। किं वचनम्, एकवचनम्। अच् इत्यत्र प्रथमा विभक्तिः, एकवचनम्। अनुनासिकः इत्यत्र अत्रापि
प्रथमाविभक्तिः एकवचनम्, इत्यपि तथैव प्रथमाविभक्तिः एकवचनम्। इदानीम् आदौ सूत्रं श्रुतम् उपदेशे जनुनासिक इत् इति। तदनन्तरं किं कृतम् अस्माभिः? पदविभागः कृतः। उपदेशे अच् अनुनासिकः इत् इति। अनन्तरं किं कृतं? तस्य विभक्तिनिर्णयः कृतः। उपदेशे इत्यत्र का विभक्तिः, अच् इत्यत्र का, अनुनासिकः इत्यत्र का, इत् इत्यत्र च का इति विभक्तेः निर्णयः कृतः। इदानीम् उपदेशे इति पदस्य अर्थः कः इति चेत्, उपदेशो नाम गतकक्षायां पाणिनिना पाणिनिपञ्चकं, पाणिनेः पञ्चकम् इति उक्तं। तत्रैव मुनित्रयं नमस्कृत्य, अथवा क्षम्यतां, मुनित्रयवचनम् अस्ति। मुनित्रयं नाम पाणिनिः, वररुचिः इत्युक्ते वार्तिककारः, अनन्तरं भाष्यकारः, मुनित्रयवचनं। मुनित्रय उक्ते वचने उपदेश इति अस्य व्यवहारः। उपदेशे इति पदस्य मुनित्रयवचनम् इत्युक्ते पाणिनिः, वार्तिककारः, भाष्यकारः इति एतेषां मुनीनां यत् वचनमस्ति तत्र उपदेशे अच्, अच् इत्युक्ते प्रत्याहारः। पूर्वमुक्तम् अकारादारभ्य ऐ औच् इति औकारपर्यन्तं स्वराः, अच् इत्युक्ते स्वराः। मुनित्रय उक्ते वचने स्वराः, एते कीदृशाः स्वराः स्युः इति चेत् अनुनासिकाः। अनुनासिको नाम नासिकया सह उच्चार्यमाणः। वर्णाः केचन एवं सन्ति ये नासिकायाः उपयोगं विना उच्चार्यन्ते। अ, आ इत्यादिषु नासिकायाः उपयोगः नास्ति। क्वचित् नासिकया सह अथवा नासिकाम् उपयुज्य वर्णानां प्रयोगः भवति। उदाहरणार्थम् अ, आ इति। ये वर्णाः नासिकया उच्चार्यन्ते अथवा ये स्वराः नासिकया सह उच्चार्यन्ते तेषाम् अनुनासिकः। नासिकया सह उच्चार्यमाणः कीदृशः? अच् वर्णाः। ये स्वराः अनुनासिकाः सन्ति ते किं भवन्ति? इत् इति संज्ञां लभन्ते। इत् इति संज्ञाशब्दः। इदानीं किं किं दृष्टम्? आदौ सूत्रस्य श्रवणम्, उपदेशे अच् अनुनासिकः इत् इति। अनन्तरं पदविभागः, उपदेशे अच् अनुनासिकः इत् इति। अनन्तरं विभक्तेः दर्शनं। तदनन्तरम् अस्य शब्दस्य कः अर्थः? उपदेशे इति शब्दस्य कः अर्थः? मुनित्रय उक्ते वचने। अच् इति शब्दस्य स्वराः, अनुनासिकः इति नासिकया सह उच्चार्यमाणो वर्णः। अयम् अपि अनुनासिकः प्रथमाविभक्तौ एकवचनान्तः। अयं शब्दः अच् इति शब्दस्तावत् प्रथमाविभक्तौ एकवचनान्तः। अनयोः परस्परं विशेष्यविशेषणसम्बन्धः। इदं विशेषणम् कीदृशः अच् इति चेत् अनुनासिकः अच्। सर्वे अच् न अनुनासिकः अच् किं भवति? इत्संज्ञको भवति। सूत्रार्थ अथवा अन्वयं पश्यन्तु। उपदेशे अनुनासिकः अच् इत् इति अयं पदानां तावत् सूत्राक्षराणाम् अन्वयः। उपदेशे अनुनासिकः अच् इत् इति। अनन्तरं किम्? इदानीं सूत्रार्थः। मुनित्रय उक्ते वचने अनुनासिकः स्वरः इत् संज्ञः स्यात् इति। मुनित्रय उक्ते वचने अनुनासिकः स्वरः इत् संज्ञः स्यात् इति सूत्रस्य अर्थः इदानीं ज्ञायते। उदाहरणं पश्यामः। एध इति धातुपाठे एध वृद्धौ इति धातुः पठ्यते। अत्र एकारः एकः स्वरः, धकारोत्तरः अकारः अपरः स्वरवर्णः। परन्तु अनयोर्मध्ये अनुनासिकः वर्णः कः इति चेत् धकारोत्तरः अकारः।
ध इति। अस्य उपदेशे धातुपाठे मुनित्रज उक्ते वचने धातुपाठे अनुनासिकः अच् अनुनासिक गुणयुक्तः अयम् अकारः स्वरः किं भवति इत्तिति संज्ञां लभते। तस्य इत्तिति नाम अनुनासिकः अकारः अनुनासिक अकारस्य इत् संज्ञा भवति। अस्य नामकरणस्य किं प्रयोजनम् इति चेत् तस्य लोपः इति सूत्रम् अग्रे पठ्यते। तस्य इत्संज्ञकस्य इत्तिति संज्ञकस्य अकारस्य लोपः भवति इत्युक्ते अदर्शनं भवति, एध् इति स्थीयते। अनन्तरं यथा अकारः ते इति शब्द प्रत्ययस्य योजनं भवति तदा एधते इति रूपं भवति। एधते इति रूपस्य आदौ एध इति धातुः कथमासीत् इति चेत् अत्र अनुनासिकवर्ण अन्त्यः आसीत्। तस्य अनुनासिक अकारस्य उपदेशे अच् अनुनासिकः इत् उपदेशे जनुनासिक इत् इति सूत्रेण इत्संज्ञा कृता वर्तते। तस्य लोपः इति कृत्वा तस्य लोपः अपि जायते। एकम् अन्यद् उदाहरणं पश्यामः। उदाहरणार्थं सु इति प्रत्ययः। सु इति प्रत्ययः तत्र सु इति उकारः अनुनासिकः सुङ् इति। तस्य उकारस्य इत्संज्ञा अनेन सूत्रेण भवति, उपदेशे जनुनासिक इत्। उपदेशो नाम मुनित्रयवचनं। मुनित्रयवचने इदं कुत्र पठ्यते इति चेत् सूत्रे चतुर्थाध्यायस्य प्रथमपादस्य द्वितीयं सूत्रमिदं ज्ञाप्रातिपदिकात् इत्यस्य अनन्तरं द्वितीयं सूत्रं स्वौजसमोट् षष्ठाभ्यां भिस् इति कृत्वा तत्र सूत्रम् आरभ्यते। तत्र आदिमः प्रत्ययः सुङ् इति। अस्य सुङ् इत्यस्य योऽयम् उकारः अच् सः अनुनासिकः वर्तते। अतः उपदेशे जनुनासिक इत् इति सूत्रेण अस्य उ इत्यस्य इत् इति संज्ञा भवति। इत् संज्ञायां सत्यां यदा इत् संज्ञा भवति तदा तस्य लोपः इति सूत्रेण तस्य उकारस्य लोपः जायते। तत्र प्रयोगः कुत्र भवति? राम स इति भवति। राम इति प्रातिपदिकं, सु इति प्रत्ययः। अत्र सु इति अनुस्वारस्य अथवा अनुनासिकस्य क्षम्यतां सु इति अनुनासिकस्य लोपः कृतः। अनन्तरं तस्य सकारस्य विसर्गः भवति रामः इति। इति इदं सूत्रम् उपदेशे जनुनासिक इत्। उपदेशे अच् अनुनासिकः इत् इत्युक्ते अष्टाध्यायी सूत्रेषु ये स्वराः सानुनासिकाः पठ्यन्ते तेषाम् इत् इति संज्ञा भवति। धातुपाठे येषां स्वराणां सानुनासिकरूपेण पाठः भवति तेषां सानुनासिकस्वराणां किं भवति? इत् इति संज्ञा भवति। एवं लिङ्गानुशासने, एवं गणपाठे, एवं अन्यत्र च। एवं कृत्वा तत्र वार्तिकेषु भाष्यकारवचनेषु च एवं कृत्वा मुनित्रज उक्ते वचने यत्र यत्र अनुनासिकः अच् भवति तत्र इदं सूत्रं गच्छति। तेषाम् अनुस्वार अथवा अनुनासिकवर्णानाम् इत्थित संज्ञां करोति। अस्य अनन्तरम् इदम् अपरं सूत्रं हलन्त्यम्। हलन्त्यम् इति प्रथमाध्यायस्य तृतीयपादस्य तृतीयं सूत्रम्। अत्र तावत् अनुवृत्तिं पश्यन्तु। किं किम् अस्ति अत्र? उपदेशे अजनुनासिक इत् इत्यस्य अनन्तरं हलन्त्यम् इति सूत्रम्। अत्र किं किं पदम् अनुवर्तते इति चेत् उपदेशे इति पदम्, इत् इति पदम्। इदानीं पदविभागः कथं भवति? हलन्त्यम्, हल् इति एकं पदम्, अन्त्यम् इति द्वितीयं पदम्। अनुवृत्तौ पदद्वयम् अपि अस्ति। उपदेशे अन्यत् इत् इति। हल् इति एकं पदम्, अन्त्यम् इति द्वितीयं पदं सूत्रे एव अस्ति। अनन्तरम् उपदेशे जनुनासिक इत् इत्यस्मात् सूत्रात् उपदेशे इति एकं पदम्, इत् इति पदं च अनुवर्तेते। इदानीं हल् इत्यत्र का विभक्तिः? प्रथमा विभक्तिः एकवचनम्, अन्त्यं प्रथमा विभक्तिः एकवचनम्, उपदेशे यथा पूर्वं सप्तमी विभक्तिः एकवचनम्, इत् इति प्रथमा विभक्तिः एकवचनम्।
हल् इत्युक्ते कः अर्थः? हल् इति शब्दस्य व्यञ्जनानि इत्यर्थः। हल् इति प्रत्याहारः। प्रत्याहारे हकारादारभ्य हल् इति शेषसर् हल् इति लकारपर्यन्तं सर्वाणि अपि व्यञ्जनानि अत्र समाविष्टानि भवन्ति। अन्त्यम्, अन्त्यम् इत्यस्य कः अर्थः? अन्ते भवम् अथवा अन्तिमम्। अन्तिमं हल्, अन्त्यम् इति हल् इत्यस्य विशेषणम्। इदं विशेष्यम् अन्त्यम् इति विशेषणं। कीदृशं हल् इति चेत् अन्त्यं हल्। यत् हल् अन्त्यमस्ति अथवा अन्तिमम् अस्ति तस्य किं भवति? इत् इति संज्ञा भवति। कुत्र भवति? मुनित्रय उक्ते वचने। इत्युक्ते धातुपाठे अष्टाध्यायी मध्ये एवं उपदेशपञ्चकेषु यत्र यत्र अन्तिमं हल् वर्तते तस्य अन्तिमस्य हलः इत् इति संज्ञा भवति। इत् इति संज्ञाशब्दः। अन्वयः कथं भवति? उपदेशे अन्त्यं हल् इत् स्यात्। उपदेशे उपदेशे अन्त्यं हल् इत् स्यात् इति पदयोगेन वाक्यं भवति। मुनित्रय उक्ते वचने अन्तिमः व्यञ्जनवर्णः इत्संज्ञः स्यात् इति। मुनित्रय उक्ते वचने अन्तिमः व्यञ्जनवर्णः इत्संज्ञः स्यात्। उदाहरणम् अ इ उण् इति सूत्रमस्ति उपदेशं मुनित्रयवचनम्। अत्र नकारः अन्तिमो वर्णः। अयं नकारः अन्तिमः हल् संज्ञकः अस्ति। व्यञ्जनम् अस्ति वा? हल् इत्युक्ते व्यञ्जनं। व्यञ्जनम् अस्ति वा? न। अन्तिमम् अस्ति वा? अस्ति। अतः तस्य किं भवति? इत् इति संज्ञा भवति। अन्त्यं हल्, उपदेशे अन्त्यं हल् इत् भवति, इत्संज्ञको भवति। अन्तिमव्यञ्जनस्य नकारस्य इत् संज्ञा भवति। तस्य लोपः इति लोपः भवति। अतः अच् इति प्रत्याहारे नकारस्य ग्रहणं न भवति। अच् इति प्रत्याहारः अस्ति वा? अ इ उण् ऋल् ऋक् ए ओम् ऐ औच् हयवरट् ऐ औच् इति पर्यन्तम् अच् इति प्रत्याहारः। तत्र प्रत्याहारे ऐ उण् इति नकारोपि वर्तते खलु। स्वराणां मध्ये नकारस्य ग्रहणं किमर्थं न भवति इति चेत् तस्य लोपः भवति। अन्तिमस्य व्यञ्जनस्य नकारस्य इत्संज्ञा भवति। तस्य लोपः इति सूत्रेण सः लुप्यते नकारः। एवं अ इ उ एतेषामेव वर्णानां ग्रहणं भवति। अग्रिमं माहेश्वरं सूत्रं किमस्ति? ऐ उण् ऋल् ऋक्। ऋल् ऋक् इत्यत्र ककारः, अयं ककारः अन्तिमो वर्तते। तस्य ककारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति। इत्संज्ञायां सत्यां तस्य लोपः इति लोपः भवति। अतः अच् प्रत्याहारे ककारस्यापि ग्रहणं न भवति। ए ओङ् इति ङकारः, तस्यापि अन्त्यत्वात् तस्यापि इत्संज्ञा भवति। इत्संज्ञायां सत्यां लोपः। अतः अच् प्रत्याहारे ङकारस्य ग्रहणं न भवति। चकारस्यापि एवमेव। एवमेव सुप् इति एकः प्रत्ययः। सप्तमी विभक्तिः, तत्र बहुवचनं। ङी ओ सुप्, ङी ओस् सुप् इति। तत्र सुप् इति पकारः अन्तिमः। अन्तिमव्यञ्जनस्य पकारस्य किं भवति? इत् इति संज्ञा भवति। तस्य लोपः इति लोपः जायते। रमा प्लस् सुप्, सुप् इति आसीत्, तस्य पकारस्य लोपे कृते अथवा इत्संज्ञायां लोपे कृते किं भवति? सु इति अवशिष्यते। रमासु इति प्रयोगः भवति। अवगतं वा? मन्ये। अस्तु, अत्र इदं इमां कक्षां समापयामः। एवं च उपदेशे अच अनुनासिक इत् हलन्त्यम् इति एतत् सूत्रद्वयम् अस्माभिः पठितं। किमर्थम् इदं सूत्रम् आदौ पाठ्यते? किमर्थं वृद्धिरादेच् इति न इति चेत् एतत् सूत्रं यदस्ति अथवा एतत् सूत्रद्वयम् अथवा अग्रे कानिचन इतोपि सूत्राणि सन्ति, तानि सर्वाणि अवगत्य एव वृद्धिरादेच् सूत्रम् अवगन्तुं शक्यते। अतः आदौ एतेषां सूत्राणां पाठः क्रियते। भवतु। प्रष्टव्यं किमपि अस्ति चेत् प्रष्टुमर्हन्ति।
संगीता भगिनी। नमस्ते महोदय, श्रूयते वा? नमस्कारः। श्रूयते श्रूयते, उच्यताम्। बहु धन्यवादः महोदय, वर्गः बहु समीचीनः आसीत्। मम सन्देहः कः इत्युक्ते, इदानीम् एक सूत्रं पूर्वतनसूत्रतः केचन पदानि ग्रहणीयानि इति उक्तवान् खलु भवता? सत्यम्। उक्तं खलु? तद् कथं ज्ञायते, कानि पदानि ततः स्वीकरणीयानि पूर्वतनसूत्रतः? तद् पाठात् ज्ञायते एवमेव। अस्तु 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 महोदय, धन्यवादः। अस्तु, अग्रे के सन्ति? जयराम महाभागः। नमो नमः। नमो नमः। श्रूयते वा? श्रूयते श्रूयते। मम द्वौ प्रश्नौ स्तः। प्रथमप्रश्नः अस्ति, अत्र भवता अनुस्वारस्य विषये, अत्र अनुस्वारः च चन्द्रबिन्दु, तयोः मध्ये कः भेदः अस्ति अनुनासिकः उच्चारणे? अनुनासिकः चन्द्रबिन्दुः। अनुनासिकः? अनुनासिकः इति उच्यते। चन्द्रः अन्यत् बिन्दु, चन्द्रबिन्दु। यथा अत्र एध इत्यत्र अयं स्वरः, स्वरस्य उच्चारणम् अनुस्वाररूपेण चन्द्रबिन्दुरूपेण प्रदर्श्यते। व्यञ्जनं यदा इति मकाररूपेण भवति, अथवा इति मकारस्य अनुस्वारः भवति। मो अनुस्वारः, मकारः अनुस्वाररूपेण। यदा यदा केवलं बिन्दु भवति तदा मकारस्य अनुस्वारः जायते। परन्तु यदा सन्धिर्भवति, उदाहरणं वदामि, तान् लिखति, तत्र तान् लिखति इत्येव दृश्यते। तत्र चन्द्र हरि ओम्। हरि ओम्। जयराम महाभागः, भवतां ध्वनिः न श्रूयते। भवतु। अत्र तेषां प्रश्नः एवमासीत् इति मन्ये। लकारः यव ल, यवलाः द्विविधाः सन्ति, सानुनासिकः निरनुनासिकश्च इति। अतः यत्र यत्र लकारस्य अनुस्वारस्य यदा लकारे परे पुनः लत्वं भवति, तत्र सानुनासिकः लकारः उपयुज्यते स्थानिवद्भावेन इति। तद् अग्रे स्पष्टं भवति, चिन्ता नास्ति। अस्तु, महेशः। नमस्कारः महोदय। नमस्कारः। अस्माभिः सूत्रलक्षणानि दृष्टानि, ते तानि अन्यशास्त्रेषु अपि प्रयुज्यमानानि वा? अन्यत्रापि एवमेव प्रयुज्यन्ते इति वा? क्वचित् नास्ति। उदाहरणाय ब्रह्मसूत्राणि तथा क्वचित् नास्ति। अत्र तावत् अयं नियमः व्याकरणशास्त्रे, यतोहि इदं शास्त्रं सर्वोपकारकम् अस्ति। उदाहरणार्थं ब्रह्मसूत्रे कथम् अस्ति इति चेत् तत् व्याकरणोपयोगी नास्ति, एवं वा? परन्तु इदं शास्त्रं यदस्ति तत् सर्वोपयोगी अस्ति, अतः दीर्घं कर्तुं न शक्यते। अतः अल्पाक्षरम् अत्र स्वीकृतं। सर्वेषु सूत्रेषु तथा अस्ति वा इति चेत् बहुत्र नास्ति तथा स्वीकरणं, परन्तु अस्मिन् शास्त्रे इदं स्वीकृतम् अल्पाक्षरम् इति। धन्यवादः। धन्यवादः। अस्तु, धीरज मदन। धन्यवादः। नमस्कारः, श्रूयते वा? श्रूयते श्रूयते।
अस्तु भवान् एकः शब्दः प्रयोजितवान् भवम् भवम् इति तस्य अर्थः किम् अस्ति कुत्र भवम् कुत्र भवम् इति वा आम् वाक्यं स्मर्यते वा slides पूर्वे भवम् कुत्र प्रयुक्तमिति न स्मर्यते मया भवम् इति शब्दस्य महोदय अन्त्यम् इति सूत्रे अन्त्यम् अन्ते भवम् इति वा अस्ति अन्ते विद्यमानम् इत्यर्थः अस्तु अन्ते भवम् इत्युक्ते अन्ते विद्यमानम् अंत में रहने वाला अथवा अंत में स्थित इति अर्थः हाँ अस्तु अन्ते विद्यमानम् तत्र कश्चित् प्रत्यय वा कश्चित् लकार वा लकारस्य प्रयोगः नास्ति लकारस्य प्रयोगः नास्ति भव इति कृदन्तशब्दः अस्तु हाँ अस्तु शत्रुप्रत्ययः एवम् एवम् शत्रुप्रत्ययः अपि न कृत्प्रत्ययः एव कृत्प्रत्ययः अस्तु अस्तु एकम् अन्यं प्रश्नमपि अस्ति यत् इत् इति शब्द किमर्थम् उच्यते इत् केवलं सूत्रे लिखितं वा तस्य कश्चित् अन्य सम्बन्धः एव यत् इत् इति शब्दः केवलं किमर्थम् उच्यते इत् इति वा इत् इति संज्ञाकरणम् इत् इति संज्ञाकरणं संज्ञाशब्दाः लघु भवन्ति इत्युक्ते अस्य दीर्घे कृते अथवा इत् इति प्रयोगः इत् इति नामकरणम् अस्तु नामकरणं लघ्वर्थं संज्ञाकरणम् इति उच्यते सर्वत्र अनुनासिकः अकारः अनुनासिकः आकारः इति कृत्वा प्रयोगः यदि क्रियते सूत्रेषु तर्हि तत् सूत्रं दीर्घं भवति विस्तृतं भवति अतः विस्तारः यथा न स्यात् इति कृत्वा लघुरूपेण संज्ञाकरणं कृतम् इत् इति यत्र इत् इति शब्दस्य प्रयोगः क्रियते तर्हि तस्य अनुस्वाराणाम् अथवा क्षम्यताम् अनुनासिकानाम् अकाराणाम् अथवा स्वराणां ग्रहणं भवति इति लघ्वर्थं संज्ञाकरणं लघुरूपेण टी इति घु इति भ इति अग्रे भवति लघ्वर्थं संज्ञा भवति एवं ते कश्चित् एब्रिविएशन्स् सन्ति एब्रिविएशन् इव अस्ति यत्र यत्र घ इति भवति तर्हि अस्य ग्रहणं यत्र यत्र इत् इति भवति तर्हि एतेषां ग्रहणम् इति एवं सत्यम् एब्रिविएशन् रूपेण अस्तु गतवर्षे एकः कश्चित् न्यूस् मध्ये कश्चित् अस्ति यत् एकः केम्ब्रिड्ज् यूनिवर्सिटी मध्ये कश्चित् शोधकर्ता आसीत् ऋषि राजपोपट् वर्य ते सः कश्चित् शोधकार्यं कृतवान् सः कश्चित् सूत्रम् तत् सम्यक् अस्ति वा नास्ति वा इति अन्यः विषयः परं कार्यं सः विषयः अन्यः अत्र मास्तु अत्र मास्तु अन्यः विषयः सः अस्तु भवतु अस्य पाठ्यक्रमस्य पुस्तकं भवान् विदितं न ह्यः यत् अष्टाध्यायी सूत्रपाठः यत्र यत्र अस्ति अस्तु यस्मिन् पुस्तके सूत्राणां पाठः क्वचित् अनुवृत्तिप्रदर्शनं क्वचित् पुस्तकेषु अस्ति क्वचित् नास्ति भवन्तः एवं कुर्वन्तु यदा यदा अत्र पाठः भवति तदा तदा अनुवृत्तेः प्रदर्शनम् अत्र भवति अस्तु अहं चौखम्बा पब्लिकेशन्स् अपि सर्च कृतवान् तर्हि अहम् एकः पुस्तकं प्राप्तवान् अमेज़न् मध्ये तस्य लेखकः आसीत् ईश्वरचन्द् अष्टाध्यायी तस्य अर्थ वा किम् आसीत् भाष्य तेन किं तत् भाष्यादिकं मास्तु भाष्यम् इदानीं भाष्यस्य अथवा तस्य व्याख्यानं यदस्ति तस्य इदानीम् उपयोगः नास्ति केवलं सूत्राणाम् अनुसरणं कुर्वन्तु अत्र सूत्राणां पाठः भवति सूत्राणाम् अर्थस्य पाठः अत्रैव भवति तस्य भाष्यस्य व्याख्यानं मा पठन्तु इदानीं कृपया सर्वेषां कृते इदं निवेदनं यत् सूत्राणां भाष्यम् अस्ति ग्रन्थेषु
तेषाम् अध्ययनं कृपया भवन्तः मा कुर्वन्तु। इदानीं सूत्रस्य पाठः अत्रैव भवति, सूत्रस्य अर्थः अपि अत्रैव पाठ्यते। तदनन्तरं यदा अहं वदामि तदा भाष्यादिकं सर्वं पठन्तु, यतोहि तत्र जिज्ञासा अधिका भविष्यति। किञ्चित् अर्थज्ञानमस्ति, तत्र किञ्चित् अधिकं लिखितं भवति, तर्हि मध्ये द्वन्द्वः जायते, अरे इदं साधु वा इदं साधु वा, एते इतोपि अधिकं वदन्तः सन्ति इति कृत्वा तत्र जिज्ञासा वर्धिष्यति। अतः तद् मास्तु। इदानीं तावत् भाष्यस्य अध्ययनं मा कुर्वन्तु। अधुना तु अहं न क्रीणीतवान्, परं यदि कश्चित् लिङ्क् अस्ति वा यत्र न केवलं सूत्रपाठः, केवलं सूत्राणां पाठः यस्मिन् पुस्तके अस्ति तत् पुस्तकं गृह्णन्तु। अस्तु, केवलं सूत्राणां पाठः। अस्तु अस्तु अस्तु। वृद्धिरादे चदेङ्गुणः एको गुणवृद्धि धातुलोपार्धधातुके इति कृत्वा यत्र सूत्राणां पाठः अस्ति तस्य पुस्तकं तत् पुस्तकं भवतां समीपे यदि अस्ति चेत् तर्हि तद्वरम्। अस्तु, धन्यवादाः धन्यवादाः। अन्येपि बहवः सन्ति प्रष्टारः, परन्तु समयस्य अभावः। कृपया सन्देहान् प्रेषयन्तु लिखित्वा, अहं तेषाम् उत्तरं प्रदास्यामि। सर्वेषां धन्यवादः। ईमेल् किम् अस्ति? व्योम संस्कृतपाठशाला। व्योमा संस्कृतपाठशाला तत् सर्वं तत्र प्रिस्क्रिप्षन् मध्ये दत्तं वर्तते तत्र आदौ। तत्र कृपया ईमेल् कुर्वन्तु, अहं सर्वेषां कृते समाधानं यथासम्भवं यच्छामि। अस्तु, सर्वेभ्यः धन्यवादाः। राम राम राम।